రాంతికుర చడేన తపనం సింధూర విందూపదే యోషం ద్యుతిబింబమానమిసాత్ జత్నాస్మిత చదుమనా శైలేంద్రం ఉచకైతవాత్ వణికుల రర్ధంగాయ శివ బహుకాళేభ్య ప్రా అస్మద్దేశే
विद्वांस धूरिण पंडिता मैथिल वाचस्पति मिश्र अपि ब्रवीति नहि काकदंत करटदंत विषये अन्वेष्टव्यः अस्ति। ब्रह्मसूत्र भाष्ये शंकराचार्यस्य भामति टीकाया तत्र वाचस्पति मिश्रेण अपि उच्यते। यदि ब्रह्म विषय सर्वे जानन्ति तरे पुनः कथम ब्रह्म जिज्ञासा भवति न। ब्रह्म विषय किमपि सर्वेषां मनसि नाना प्रकारकाणां तु वैमत्यम् अस्ति। एतस्सु वैमत्येषु इदानीम् अहं किञ्चित् तस्य विमतम् अहं परिशोधनार्थं परिशीलनार्थम् एतत् करोमि। तस्य आशयः अस्ति नहि कश्चित् काकदन्त करटदन्त अत्यन्तं हे विषयम् अधिकृत्य कार्यं करोति। एतस्य वक्तव्यस्य इत्थं लक्ष्यम् अस्ति यत् भवन्तः पश्यन्तु ये शोध विषयं स्वीकुर्वन्ति शोध विषयस्य चयनं कुर्वन्ति शोध कार्यं कर्तुं जद्रुचा विषयं ते चयनं कुर्वन्ति किं न ते शोध विषयं स्वीकुर्वन्ति कुतः यत्र जस्मिन् विषये विचिकित्सा वर्तते जस्मिन् विषये सन्देहः अस्ति तद् विषयं मोरसीकृत्य ते किं कुर्वन्ति शोधकार्यं चालयन्ति। अपि च यदि अतिप्रसिद्धः विषयः ज्ञाप्तविषयः अर्थात् स्थितालोकस्य मध्यवर्ती कश्चित् घटस्य घटत्वे सन्देहो नास्ति अतः तत्र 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 घटत्वविषये यदि कश्चित् शोधः कुर्यात् तर्हि जनाः शिष्यन्ति। अस्माकं देशे विद्वांसः किं कुर्वन्ति सरलमार्गम् अनुसरन्ति। कालिदास की कविता में नारी कालिदास की कविता में ब्रह्मचारी कालिदास की कविता में वनस्पतयः कालिदास की कविता में कुत्र प्रसाधन विषय इत्यादिकं बारं बारं भूयो भूया तान विषयान अधिकृत्य अस्माकं शोधछात्रः हिन्द्या संस्कृते च शोधप्रबन्धानां निर्माणं कुर्वन्ति अर्थात् तत्र बाहुल्येन चर्वितचर्वणदोषदुष्टः भवति। मित्राणि तदर्थम् अस्माभिः चिन्तनीयं भवति यत् शोधप्रविधि ज्ञातव्या काचित् विधिः अस्ति तया विधिना यदि वयं कार्यं कुर्मः तर्हि सफलकाम भविष्यामः। तदर्थं जनाः वदन्ति इदानीं दूरदर्शनफलके लिखितमस्ति वरिष्ठ गवेषकः जगन्नाथस्य गवेषकः यदि कश्चित् किमपि प्रवचनं करोति तस्य नाम्ना सह संयोजयति गवेषकः वरिष्ठ गवेषकः। एतत् सर्वम् उपहासाय भवति किमर्थम्। वेल आई वुड लाइक टू से ड्रॉ योर काइंड अटेंशन फ्रेंड्स could you say what is the difference between knowledge and information? Knowledge is something else. T.S. Eliot says that in this modern time, information is consuming knowledge. Arthat, we deem to know information as the knowledge. Kevalam vartayeva asmakam bhavati jnanam.
अरे वार्ता कथम ज्ञानम भविष्यति, पुनः ज्ञानम भवति किम करोति प्रज्ञानम गिलति, द नॉलेज इज कंज्यूमिंग विजडम, टीएस इलियट, इतने न एतदेव तस्मिन् समये विंश शतकस्य शतकस्य प्रथमे पादे उद्घोषयामास। अतः संदर्भेस्मिन् जा कोपि सुक्ष गृहे उषित्वा यत् किमपि किमपि पुस्तकानि पठति तत्र गवेषणा तत् पदवाच्यं न भवति, स शतसंख्यकानां पुस्तकानां अध्ययनं करोति, शतपुस्तकानां अध्ययनेन न कश्चित् गवेषकः स्यात्। किमर्थं? यतो हि गवेषणा विषये किं वक्तव्यम् अस्ति। गवेषणा नाम टु नो मोर अबाउट ए लिटिल थिंग, ए लिटिल ऑब्जेक्ट, टू नो मोर अबाउट ए लिटिल ऑब्जेक्ट। बट ऑर्डिनरी स्टडी, व्हाट इज ऑर्डिनरी स्टडी? टू नो जनरली अबाउट ऑल सब्जेक्ट। सो व्हाट एवर पीपल नो इज नॉट ऑब्जेक्टिव नॉलेज। निश्चय प्रथम ज्ञानम, निश्चयात्मक ज्ञानम कस्मचित विषय से उपरि, विषय निष्ठता वर्तते यत्र तत्र भवति किम शोध कार्यम भवति। या किमपि किमपि दूरदर्शन जंत्रे प्रलपति तस्मिन् फलके स शोधकः न भविष्यति, संशोधकः न भविष्यति। संशोधकः जस्य विषय जानाति स सर्वेभ्यः अधिकं जानाति, एवमपि तस्य जा वर्तते निदेशकः तस्मादपि अधिकं जानाति चेत् सः गवेषक पदवाच्यः। अतः भवन्तः जानन्ति जे जा खलु पीएचडी करोति स एव गवेषकः, तथापि न पीएचडी कृत्वा गवेषणा कर्तुं तस्य योग्यता अर्हति। पीएचडी को कार छात्र न तु गवेषक, तो गवेषक छात्र गवेषणा शिक्षयति प्रशिक्षक प्रशिक्षण करोति। अतः तत्र गवेषणा बहु गंभीर विषय अस्ति, यथा अस्माकं सचिवेन उक्तं मार्कंड दास, डॉक्टर मार्कंड दास महोदय वेदांतिना बहूनां ग्रंथानां प्रणेतारः, किम् उक्तवन्तः? गोवेषणा, गो नाम किम्? शास्त्रादिवान् पिंड विशेषः गौ न, गो नाम आलोक प्रकाश, आलोकस्य एषणा, आलोकस्य अन्वेषणम्, कस्य आलोकस्य? सत्यालोकस्य, सत्यस्य अन्वेषणम्। गवेषकः किं करोति? तस्य सम्पूर्णे जीवने एकस्य सत्यस्य, न्यूनतमस्य सत्यस्य अन्वेषणं करोति। सत्यश्रवस यथा ऋषयः सत्यश्रुतयः तथैव सः सत्यान्वेषणं करोति। साहित्ये, व्याकरणे अथवा वेदान्ते, वेदे जत्र कुत्र वा पुराणे धर्मशास्त्रे न्याये वैशेषिके सांख्ये योगे यत् किमपि स करोति अन्वेषणं, सूक्ष्मेक्षिकया अन्वेषणं करोति। माइक्रो स्टडी, ही मेक्स ए माइक्रो स्टडी, अणु अध्ययनम्, अत्यंतम अणु विषय, अणु विषयकम् अध्ययनं करोति। तरि तस्मै वयं वदामः सः गवेषकः।
बाबा जना सन्ति ते करना करनी तया किमपि किमपि श्रुत्वा किमपि किम यथा जग्राह पाठ्यम ऋग्वेदात् सामेभ्य गीतमेव च तस्य प्रतिलिपिकरणं कृत्वा स स्वयमेव आत्मानं गवेषकः इति आत्मघोषित गवेषकः इति मन्यते सद्वृथा अस्फालनमेव। अतः प्रथमतः गवेषकस्य का योग्यता स्यात्? गवेषकस्य योग्यता भवति सत्यस्य अन्वेषणं। सत्यस्य अन्वेषणे बहु बाधा सन्ति, स्फारी भवन्ति आपदा तथैव जत्र कुत्रचित् गमिष्यति राज्य संग्रहालयं अथवा कश्चित् पाठागारं गच्छतु कुत्रचित् गच्छतु न कोऽपि तत्र भवन्तं श्रोष्यति, सर्वे एव असौविध्ये पातयन्ति, भवन्तः हताशा भवन्ति, परन्तु भवन्तः सत्यस्य अन्वेषणं कुर्वन्ति। अतः सत्यस्य अन्वेषणसमये हताशो मा। अन्यत् किं गवेषकस्य लक्षणं भवति तस्य चक्षुः चतुर्षु दिक्षु वर्तते, अर्थात् चतुर्षु दिक्षु कथम् अचक्षुः भवति कस्यचित्? नाम प्रत्येकस्य पदार्थस्य श्रवणमात्रेण तत्र तस्य मनसि विश्लेषणं स्यात् चेत् तस्य गवेषणायां तस्य सहयोगं मिलिष्यति। अतः क्रिटिकल् औट्लुक् आफ् दि म्याटर् शोधप्रविधि समये यत् शोधविषयाः किं क्रियते गृह्यते विगृह्यन्ते शोध विषयाः तस्मिन्नेव समये बहु सूक्ष्मकया ग्रहीतव्या, पुनः तस्य मनसि विश्लेषणात्मका बुद्धि स्यात्। अन्यत् किम् अस्ति गवेषणा दृष्टि, पश्यतु यथा कस्यचित् कुत्रचित् आतफलस्य पतनं जातं शतसंख्यकानां सहस्रसंख्यकानां लक्षसंख्यकानां कोटिसंख्यकानां फलानां अधःपतनं भवति पक्वफलानां, परन्तु न्यूटन कथं तस्य पक्वफलस्य अधःपतनं भवति उपरि कथं न उड्यते इति चिन्तायामेव तत्र माध्याकर्षण शक्ते हे महाकर्षण शक्ते आविष्कार आते रंग, अर्थात रिसर्च इनसाइट कथम अस्ति। वयं सर्वे साहित्यिका व्याकरण शब्द शक्ति विषये वयं विवेचयाम, मीमांसका नैयायिका शब्द व्यापारेण व्यापारिता वयम्। अतः शब्द श्रवण मात्रेण तस्यार्थस्य विश्लेषणम् अस्माकं मनसि भवति न वा, तदपि चिन्तनीयम्। स तन्निमित्तं विश्लेषणात्मका बुद्धि अपि च शोध गवेषणा सूक्ष्मदृष्टि स्यात्। अनन्तरम् एतत् खलु आवश्यकमस्ति अस्माकं शोधछात्राणां पर्सनालिटी व्यक्तित्वं खलु
अतीव गुरुत्वपूर्ण अस्ति यदि कुत्रचित् शोध छात्र स्वस्य व्यक्तित्वे व्यक्तित्वस्य अभाव वर्तते स शोध कार्यम तथा न करिष्यति। किमर्थम व्यक्तित्वस्य वर्धनम कथम भविष्यति कथम तत्र भीति ही न स्यात् जः को वा भवतु। यदि किमपि कमपि मतम उपस्थापयति तस्य यथार्थता यथार्थताम् अवबुद्ध्य तत्र खंडन मंडनम अवश्यमेव कर्तव्यम्। तर्क सिद्ध खंडन मंडनम कर्तव्य साइंटिफिकली वैज्ञानिक शैलिया खंडन मंडन कर्तव्य। अतः शोध कर्तो या जत व्यक्तित्वम अस्ति तद व्यक्तित्वम किम करोति जीवने किमपि मौलिकम रचयितुम कर्तुम दस्य इच्छा न वर्तते स गवेषणाम न करिष्यति स केवलम अन्यस्य कस्य मस्तक अधः स्थितस्य उपादानस्य अपरस्य कस्य मस्तके दास्यति या तो क्या था मुंडे तब तदर्थम मौलिकता न वर्तते मौलिक चिंतनम जर कर्तव्य अस्माभि अस्माकम मनसि अस्माकम जीवन शैली अपि अस्माकम चिंतन शैली अपि अस्माकम वार्ता कथोपकथनम समग्रतया पूर्णांग व्यक्तित्वस्य निर्माणं यदि वयं न कुर्मः तरी अस्माकं भीतिर भविष्यति। अरे एष खलु महापुरुष अस्ति एष यत् लिखति तदेव सत्यम् न तन्न सत्यम्। पश्यन्तु कुमारलभट्ट कुमारलभट्ट यदा वदति किं वदति कुमारल वदति यत् अभिहितान्वयवादः अभिहितस्य अन्वयः। तरी तस्य शिष्य प्रवृत्ति ना ना भवंत यद वदन्ति तत्र शब्द बुद्धि कर्मणां विरम्य व्यापार अभाव निरतया पुनरुत्थान अभाव। अर्थात शब्दानां अभिधानेन अर्थस्य परिप्रकटनम् भवति आदौ तावत् अभिधानेन पुनः अन्वय भवति अर्थात अभिहितस्य अन्वयम् भवति। परंतु ते वदन्ति नहि नहि आदौ अन्वयम् भवति अन्वयानन्तरम् अभिधानम्। अतः एतत् यत् मतम् प्रभाकर मिश्रेण अर्थात गुरुमतम् भाट्टमतस्य खण्डनम् करोति च तस्य गुरु बट इट डिफर्स विथ रेस्पेक्ट अलम मान्यानाम पूर्वाचार्याणा कटाक्ष निक्षेपेण इति आनंद वर्धनाचार्य उक्तम। वयम सर्वेषां मतानां खंडनं कर्तुं सिद्धाः स्म परंतु यथा पंडित राज जगन्नाथेन औदत्यं प्रकटयामास तथा औदत्यं साहित्यिकस्य भाषाया अथवा विद्वत भाषाया न शोभते। तदर्थम आनंदवर्धनाचार्य एवं उत विद्वान स किम ब्रवीति अलम मान्यानाम पूर्वाचार्याणाम कटाक्ष निक्षेपेण पूर्वाचार्याणाम मतस्योपरि कटाक्ष निक्षेपणम न कर्तव्यम् परंतु तेषां मतानां खंडनं कर्तव्यम्। अतः पूर्वपक्षस्य खंडनं स्वमतस्य मण्डनं इयं विधि प्रचलिता वर्तते। अतः तत्र एतत् सर्वं आं वच्मि किमर्थं न यः खलु गवेषणं करोति तस्य इयं योग्यता स्यात् यः एमए पास करोति यः नेट गेट स्लेट पास करोति अथवा विश्वविद्यालय से कश्चित यदि परीक्षाएं उत्तीर्ण भविष्यति स गत्वा शोध प्रविधिं करिष्यति च
सखी में कौन निश्चित जगरा पाठ्यम्बत इतस्तता अन्य संयोज्य क्योंकि संकलज दास्यति चेत तथा किम भविष्यति शोध कार्यम कर्तुम इंडिपेंडेंट माइंड स्वाधीन स्वतंत्र चेतन चिंतन जत किमपि उक्तम रमारंजन मुखर्जी महोदयेन हाय तस्य पोएटिक्स वर्तते न पुस्तकम संस्कृत पोएटिक्स परंतु स किम कृतवान बहुषु स्थलेषु स किमपि किमपि मतम दत्तवान तस्य उल्लेख न वर्तते कस्य मतम किम मतम बहुलेर तत्र प्रमादाः सन्ति परमन्तु ये तो मम मान्याः परीक्षकाः आसन् परन्तु वयं यथा यदा लिखामः पठित्वा अस्माकं मतं दद्मः तस्मिन् समये वयं नम्रतया तस्य मतस्य खननं कुर्मः पुनः गवेषणा प्रविधि विषये विवेचना प्राग मया उच्यते पुनः कश्चित् गवेषकः सदैव सिद्धः स्यात् तस्य मनसि स विषय सदैव स्यात् उच्यते उदाहरणं उच्यते यथा यदा उल्कापातः भवति उल्कापात समये यदि कश्चित् किमपि संकल्पं करोति तत्क्षणादेव तत् फलति भवन्तः वदन्ति एतत् अतीव सहज विषय सरल विषय यदा उल्कापात भविष्यति वयं तत्क्षणादेव संकल्पं करिष्यामः अतः अस्माकं संकल्पं फलिष्यति न तत् न सहज विषय जस्य मनसि निरन्तरेण वर्तते स संकल्प उल्कापात समये स्वतः आगमिष्यति अतः तत्र किं भविष्यति तस्य फलं फलिष्यति तदर्थं जा खलु शोध विषयं कर्तुम् इहते चेष्टते शोध कार्यम् सदैव तस्य मनसि स विषय स्यात् हस्तामलकवत् हस्तामलकवत् तस्य विषयस्य अभिज्ञानम् तस्य विषयक सम्यक् ज्ञानं भवेत् यतः अहम् अस्मिन् विषये ज्ञास्यामि अतः तस्य समीपे सदैव लेखन सामग्री स्यात् लैपटॉप भवतु अथवा तस्य समीपे क्रोड़ संगणकं भवतु अथवा किं भवति तत् स्मर्यते टैबलेट भवतु अथवा किमपि किमपि भवतु कंप्यूटर भवतु अथवा मोबाइल फोन भवतु परंतु कर्गजम अथवा जत किमपि जत कुत्र गत जत्र कुत्र चिति आप्त पुरुषस्य मुखा जत किमपि शृणोति असौ तत्क्षणादेव तस्य लेखनम अथवा रिकॉर्डिंग कर्तव्यम् अतः आप्त पुरुषाणां वचनम एकस्याम पृष्ठायां तत्स्यात् चेत् तदनुगुणं तस्य शोधकार्यस्य अभिवर्धनं भविष्यति अब तो आप्त पुरुषाणां सिद्ध पुरुषाणां विदुषां सत्संगं कर्तव्यं तेई साकं वार्तालाप कर्तव्यः शोध विषये भवन्तः षण्मासेषु यत् ज्ञानं प्राप्स्यन्ति एकस्य विदजनस्य समीपे अर्धहोरा उपवेशेन तत् फलं प्राप्स्यन्ति इति मम अनुभवः पश्यन्तु मित्राणि शोध प्रविधि का वर्तते यथा कश्चित् राजनीति विज्ञाने श्रेष्ठ पुरुष राजनीतौ दक्ष न भविष्यति
भवेत नौबा, परंतु मूर्खो भी राजनीति कर तुम सकता स्यात्। कश्चित पशु डाक्टरों भी, पशु चिकित्सकों भी राजनीति विज्ञान कार्य दक्ष भविष्य राजनीति विज्ञान सदा जाना कथम संभवती तत् अस्माकम उत्कल विश्वविद्यालय से अतीव सुगृत नामधेय आचार्य श्री रामचंद्र दास तत्र राजनीति विज्ञान से राजनीति विज्ञान अखिल भारतीय राजनीति विज्ञान कांग्रेस अध्यक्षता पदवी अवाप। परंतु तदा तस्य राजनीतौ प्रत्यक्ष राजनीतौ प्रविष्टः तत्र विधान सभा सदस्य निमित्तं मतदाने नियुक्तः प्रवृत्तः तस्य कश्चित् एकः अधम छात्रः तृतीय श्रेण्याम् उत्तीर्णः सः तस्मात् सः श्रीरामदास महोदया पराभूत सह बहु मतेन विजित आसीत् तस्य शिष्य अधम शिष्य तथेव रिसर्च मेथडोलॉजी अथवा शोध प्रविधि भवति बाड़ी बाईगण अर्थात वाटिकायां उद्यानस्य वृन्ताकम् न तो पुस्तकस्य वृन्ताकम्। पुस्तके वृन्ताकस्य क्षेत्र निमित्तं बहु ग्रन्थाः सन्ति कति प्रकारकाः वृन्ताकाः सन्ति अथवा कदळी क्षेत्र निमित्तं कदळी उत्पादन निमित्तं ग्रन्थाः सन्ति कृषि विश्वविद्यालये कलवाम अस्मि न बहवः ग्रन्थाः सन्ति परन्तु जस्य हस्ते एक एव कदली फलम वृन्ताकम् न फलति स विफलः। तथैव यथा भवन्तः पश्यन्ति न समुद्रतीरं समुद्रतीरे गत्वा सन्तरणं यः करिष्यति नुड़िया बालः स सन्तरणदक्षः परन्तु भवन्तः संतरण विषय बहु ग्रंथा अनादित्य अतीव दक्षा सन्ति एमएलए स्टाइल सीट मैनुस्क्रिप्टोलॉजी अनंतरम पुनः पुनः शोध प्रविधि पाश्चात्यस्य प्राच्यस्य परंतु शोध कार्ये दक्षा न भवति बाबा केवलम आजीवनम शोध प्रविधिं पाठयन्ति प्रत्युत शोध प्रबंधम एकमपि न लिखन्ति अतः तेषां प्रत्यक्ष ज्ञानम् आवश्यकमस्ति। तन्निमित्तम् इदानीं पश्याम कति प्रकारकाणां शोधकार्याणां व्यवस्था अस्ति वैज्ञानिकं शोध प्रवि वैज्ञानिकी शोध प्रविधि तत्र थियोरिटिकल केवलं सिद्धान्तस्य अध्ययनं कुत्रचित् विश्लेषणात्मक शैली वर्तते तत्र टेबल्स चार्ट्स नाना प्रकारकाणां चित्राणां अवबोधनम् पुनः कुत्रचित् समाज विज्ञान शैल्या बिहेवियरल स्टडी व्यवहार अध्ययन सोशल साइंस रिसर्च एनालिटिकल इज बोथ सोशल साइंस एंड ह्यूमैनिटीज थियोरिटिकल इज फिलोसफी साइंस ऑल्सो योगा सो मेनी थिंग्स देन मेडिकल रिसर्च केस स्टडी इन सोशियोलॉजी इन साइकोलॉजी जना अभी तत् पठन्ति परंतु एतेषु सर्वेषु भवन्तः न मानयन्तु यत् वयं
पठाम संस्कृतम तरी संस्कृत प्रविधि मते एतेषां प्रविधीनां कुत्र आवश्यकता अस्ति अस्ति वैज्ञानिक अध्ययन निमित्तं केषाञ्चित् चित्राणां निर्माणं सारिणी निर्मातव्या इयं खलु प्रविधि क्षम्यताम् सर्वेषां ये भवन्ति संस्कृत छात्राः तेषामपि आवश्यकता अस्ति लौ छात्राणामपि अस्ति योग छात्राणामपि किमर्थं यदि कश्चित् वृक्षायुर्वेदस्य उपरि कार्यं करोति वृक्षायुर्वेदे कस्यचित् वृक्षस्य वर्णना वर्तते तत्र कथञ्चित् तत्र वृक्षेषु कुणपं दातव्यं भवन्तः कुणपं दास्यन्ति कुणपदानेन वृक्षाणाम् अभिवर्धनं भवति तर्हि कथम अभिवर्धनम भविष्यति केषां चित् कुणप प्रयोग भवति सार प्रयोग भवति केषां चित् सार प्रयोग न भवति केषां चित् सार प्रयोग भवति स्वल्प सार प्रयोग भवति इरेगुलर सार प्रयोग कदा कदाचित् कथया अतः त्रि प्रकार काणां वृक्षाणां अध्ययनं सप्ताहांतं कर्तव्यं तत्र स्टैटिस्टिक्स परिसंख्याने तव्या योग छात्राः सन्ति ते किं कुर्वन्ति योगस्य एकस्य आसने अमुक रोगस्य निदानं भवति यदि रोगस्य निदानं भवति तर्हि कति जना योगं कुर्वन्ति कति जना केवलम् औषधं सेवन्ते कति जना औषधं सेवन्ते योगं कुर्वन्ति कति जना किमपि न कुर्वन्ति तर्हि कंट्रोल ग्रुप टीजी ट्रायल ग्रुप ट्रायल वन ट्रायल टू ट्रायल थ्री ट्रायल फोर एवं प्रकारेण योगशास्त्रस्य अध्ययनमपि भवति इदानीं नूतन गवेषणा शैली यदि वयं न स्वीकुर्मः केवलं थियोरिटिकल मेथड द्वारा केवलं चर्बित चर्पणं भवति अमुक महाकाव्ये अमुक प्रत्यय अन्य कश्चित् आगमिष्यति सम्मुख महाकाव्ये सम्मुख प्रत्यय एवं प्रकारेण ते शोध प्रविधिं कुर्वन्ति तत्र ज्यामिता भवति ज्ञानस्य वर्धनं न भवति अतः नूतन शैल्या वयं करिष्यामः अहं मन्ये एनालिटिकल शैली एनालिटिकल नाम विश्लेषणात्मका शैली विश्लेषणात्मका शैली काव्यशास्त्रेषु बहु आवश्यकता वर्तते न केवलं काव्यशास्त्रेषु अपि तु काव्येषु पुनः इदानीं किं भवति द्वेधी गति भवति गतिर् द्वेधी भवति आधुनिकशैल्या तेषां तु अध्ययनं पुनः प्राचीनशैल्या अध्ययनं उभयोः मिलित्वा अध्ययनम् एतत् कृत्वा अपि पोएटिक् क्रिटिसिजम् लिटररि क्रिटिसिजम् अथवा
साहित्य समालोचना शास्त्राणि प्रवर्तन्ते, तथा एनालिटिकल मेथड इज मोस्ट इम्पोर्टेंट। अनंतरम भवति बिहेवियरल मेथड सोशल साइंस, व्यवहारात्मक शैली। व्यवहारात्मक शैली तो धर्मशास्त्रेषु ग्राह्यं भवति, परंतु न कश्चित् धर्मशास्त्रे व्यवहारात्मक शैली स्वीकरोति। सके ते किं कुर्वन्ति, अमुक धर्मशास्त्रे विवाद, समुक अमुक ब्रह्मचारी, समुक शास्त्रे उत्तराधिकार नियम, एवम एव केवलम् इतिहास निर्माणं कुर्वन्ति, तत्र शोध प्रविधेः निमित्तम्। बिहेवियरल मेथड अपि तैः ग्राहितव्यम्। थ्योरिटिकल मेथड, थ्योरिटिकल मेथड अर्थात सैद्धांतिक उपाय, सैद्धांतिक उपायों भी वेद प्रभृतीनां ग्रंथानां, वेद वेदांग प्रभृतिषु बहु कार्यम अवशेषम अस्ति, अतः तत्र सिद्धांतस्य प्रयोगः भवति। अपि च सर्वेषु शास्त्रेषु कुत्रचित् कुत्रचित् कस्यचित् सिद्धांतस्य कुत्र प्रभाव अस्ति, केन प्रभावेण अयम सिद्धांत विनिर्मित, कौटिल्यादि अर्थशास्त्रेषु अपि एतत् करणीयं भवति। मित्राणि, इयम् एका शैली, इयं शैली निश्चयप्रदतया एतेषु कतिचन भवन्ति ऐतिहासिक शैली, केचन भवन्ति विश्लेषणात्मक शैली। ऐतिहासिक शैली का ना संखलिखित धर्मशास्त्रे शास्त्रस्य शास्त्रे उत्तराधिकार नियम उपरि अन्येषां धर्मशास्त्राणां प्रभाव। कालिदासस्य उत्तराधिकार नियमे केषां केषां गृहसूत्राणां धर्मसूत्राणां प्रभाव, एतत् सर्वम् ऐतिहासिकी शैली। परंतु विशेषणात्मक शैली तो भिन्ना अस्ति। जत विषय जत जरं दर्शन विषय मया उक्तम्। इदानीं अनन्तरम् अहम् अन्यस्मिन् आगामिनि गुरुवासरे अहम् तस्मिन् विषये पुनः अधिकं तस्य विस्तारः भविष्यति, नूतन विषय अपि अहम् वदिष्यामि। तथापि कश्चित् गवेषकः आदौ अध्ययनम् अधिकाधिकतया बाहुल्येन कुर्यात्, यथा अस्माकं राजशेखरेण उक्तम्। किम् उक्तम्? अभ्यासः, शास्त्राभ्यासः, शास्त्राभ्यासेन शास्त्रव्युत्पत्तिः, शास्त्रव्युत्पत्तिद्वारा प्रतिभायाः स्फुरणम्। भगवतः परमेश्वरस्य संसारे सर्वेषां हृदि सा प्रतिभा वर्तते, सा योग्यता वर्तते, परन्तु तस्य परिप्रकटनं न भवति। परिप्रकटनं कर्तुम् अभ्यास, अभ्यासानन्तरं व्युत्पत्ति, व्युत्पत्ति लभ्यस्य पुनः प्रतिभा या आभास। अस्तु तावत् अहम् अद्य एतेन श्लोपवाक्येन विरमामि। मम इच्छा अस्ति भवन्तः एतस्मिन् विषये माम् अधिकाधिक प्रश्नान् पृच्छन्तु, तेषाम् उत्तराणि अहं ददामि। पुनः आगामिनि गुरुवासरे अपि अधिकाधिक प्रश्नानां, तु प्रथमं तावत् प्रश्नानां प्रेषणं कुर्वन्तु, तस्य उत्तराणि अहं दास्यामि। धन्यवादः। भारत माता की जय। अस्तु नमो नमः आचार्यः। कृपया मनसि संदेह आयाति चेत् पृच्छन्तु इति अनुरोधः। स्वागतम्।
सर, इज देयर एनी प्रॉपर मेथोडोलॉजी इन सांस्कृतिक रिसर्च? लिसन, व्हिच देयर इज मोर एप्लीकेबल इन सांस्कृतिक रिगार्डिंग सांस्कृतिक रिसर्च? करेक्ट, योर क्वेश्चन इज रिलेवेंट. यू सी, संस्कृत इज ए वेरी वास्ट. इट डिपेंड्स ऑन व्हाट टाइप ऑफ सब्जेक्ट यू हैव चूजन इन संस्कृत. इट डिपेंड, टेल मी द सब्जेक्ट, बिकॉज ऑल कैनॉट बी ट्रीटेड अंडर वन हेडिंग, अंडर वन हेड. इट रिक्वायर्स डिफरेंट अप्रोच फॉर डिफरेंट डायमेंशन ऑफ स्टडीज. सो एनी बॉडी ही वांट्स टू मेक ए क्रिटिकल स्टडी ऑफ पद्म पुराण, सो व्हाट ही विल डू, ही हैज टू नो मैनुस्क्रिप्टोलॉजी. द मेथड्स ऑफ मैनुस्क्रिप्टोलॉजी इज वेरी मच एविडेंट, वेल नोन, वेल well established methods, which is accepted by whole world, the different scholars of whole world. So you will consult manuscripts, compare them accordingly, you take the methodology of research, manuscriptology. But if you want to write something on as for example, you have done, what is your subject, topic of research, Viraja? Sir, human consciousness and yogic concepts as reflected in the Yajurvedic Upanishads. So here, the methodology is both historical and analysis. Analytical. Yes, historical, sir. When you collect the data, you have to collect the data from Yajurvedic Upanishads, and then you make study of those Yajurvedic Upanishads. So the place where yoga and spirituality is exposed, they will be enumerated, they will be collected in the form of tables, in form of diagrams, and your analysis will accordingly be made, how far your collection. The collection depends on your analysis. So you collect them, then you analyze them, then conclude. So these are the three steps of your research. Similarly, if anybody is desirous of writing a historical method, research on the historical methodology, this is a historical methodology which will be very much fruitful for you. But in the end, since you are going to expose something new, you have to primarily you have to keep in your mind that what the Chandogya Upanishad, Yajurveda Upanishad, you mean the Yajurveda, Satapatha Brahmana, and all other Upanishad, Satapatha, Pradhanaka Upanishad, and Kotha. Isavasya Upanishad, Kotha Upanishad, and Taittariya Upanishad, Taittariya Upanishad, Yajurveda Upanishad. So all these Upanishads you collected. So at in those collection, since the priority or their propriety or their tradition starts from Isavasya to Katha Upanishad, Grame Grame Kathakam Kalapakam cha. So from Isavasya to Katha Upanishad, on the way you get Bharadaranyaka Upanishad, and you get all other Upanishads. So gradually the ideas of yogic mental spiritual knowledge developed and found its culmination in Katha Upanishad. So the method is also, it is like a deductive method.
So our inductive method, you grow up gradually, and then you find the conclusion. अर्थात आरोह अवरोह प्रविधि वर्तते, आरोह प्रविधि अनुसार तब तबत जे जे विषय है तत्र सन्निविष्टा सन्ति उपनिषदसु तेषां पुनः सज्जीकरण भवति ऐतिहासिक दृष्ट्या, पुनः तेषां सिद्धांतस्य कथम परिस्फुटनं भवति धीरं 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 परिस्फुटनं भवति तदनुगुणं सिद्धांतस्य परिप्रवर्तनं भवति। अतः संस्कृत साहित्यस्य मेथोडोलॉजी तद्वर्तता प्रविधि वर्तते, इतिहास संस्कृत पुराणानां प्रविधि भिन्ना अस्ति, वेदस्य प्रविधि अपि भिन्ना अस्ति, यतो हि तस्य शोधकर्तुः लक्ष्यानुगुणं तथ्यानुगुणं प्रविधि भिन्ना अस्ति। परन्तु सामान्य प्रविधि या वर्तते सा प्रविधि तु वर्तते यत् उपक्रम उपसंहार इत्यादिकम् इत्यादिकम् सर्वं समानम् अस्ति। अनन्तरम् अन्यत् स्पष्टम् अस्ति, स्पष्टम् अस्ति, स्पष्टम् अस्ति, धन्यवादः। अनन्तरम् अन्य कश्चित्, हरि गुरुपादा नमो नमः, गुरुपादा नमो नमः, अहं मम एकः प्रश्नः अस्ति, अहं पंकज वदामि गुरुपादा। What is the best way? What is the best way to work is a good research. Best way to work as a good researcher. Sir. Sir. You mean to say so? So best way is to keep your eyes open for the subjective desire to know and pinpoint. बहुशाखा इट इज श्रीमद भगवद गीता इट इज सेड बहुशाखा अनंतास्य बुद्धयो व्यवसायिनः। देयर आर मेनी स्टूडेंट्स और टीचर्स रिसर्च स्कॉलर्स सो कॉल्ड एक्सपर्ट्स व्हाट एवर यू आस्क दे विल राइट ए पेपर ओवरनाइट रात्रि रात्रि मध्य संदर्भ द्वयम ते लिखिष्यन्ति सकलेषु विषयेषु ते प्रबन्धान् लिखन्ति तत्र तेषां प्रबन्धानां वैशिष्ट्यं न भविष्यति न फलिष्यति यतोहि ते तु बहुशाखिनः। भगवद्गीतायाम् अपि तस्य उत्तरम् अस्ति बहुशाखाय अनन्ताश्च बुद्धयो व्यवसायिनः, अतः अव्यवसायी भविष्यति। सो कन्सेन्ट्रेट् आन् वन् सब्जेक्ट्, कन्सेन्ट्रेट् आन् वन् टापिक्, then develop it gradually. The whole life you will take to develop. You see, Professor J.L. Brookington from Harvard University. Edinburgh University. Professor J.L. Brookington is writing, his wife also, writing on Ramayana for the whole life. I have seen him for last 35 to 40 years. He is still writing on Ramayana. And writing on writing on thousands of pages on Ramayana, different dimensions of Ramayana, different editions of Ramayana, different translations of Ramayana, different recensions of Ramayana, different versions of Ramayana. So again and there, Mrs. Brookington, wife of J.L. Brookington, she is also writing different theoretical methods, theoretical topics on Ramayana. So both of them for last 50 years to 60 years, they are studying Ramayana. So they are known all over the world as Ramayana scholar. But if you write today on Ramayana, tomorrow on Gita Govinda, the other day on Veda, the next day on Arthashastra, then dharma shastra, then kama shastra, you will be known nowhere because your paper will be not speaking something new because you are a pallavagrahi. Pallavagrahita tvena tava sodha pravidhi sodha karyam navavishyati. Ataha namahesa anurodha. Jasani vise bhavatam dishesa adhyayanamasti tada vise madhika adhika.
साजीवनम तस्ने विषये कुर्वन्तु। हाँ भवन्तः वेदान्तं पठिष्यन्ति, न्याय पठिष्यन्ति, वेद पठिष्यन्ति, तत्र सर्वे परिपूरका भवन्तु भवतां अध्ययन शास्त्रस्य। अवगतम्? आम आम पंकज। आम महोदय, धन्यवाद धन्यवाद। नेक्स्ट नेक्स्ट नेक्स्ट। सर सर पल्लव ग्रही न बुद्धते। सर पल्लव ग्रही कौन सर? अरे पल्लव ग्रही ये सुशांत है। सुशांत नहीं सर, वो सुशांत नहीं, नहीं सुशांत राज वर्तते मात्र। हाँ हाँ सुशांत राज है। अरे उसमें पल्लव ग्रही, अरे उसमें उसमें पल्लव पल्लव ग्रहिता किम बदत पल्लव ग्रहिता नाम पत्र पल्लव। अस्य वृक्ष से एकम पत्र, तस्य वृक्ष से एकम पत्र इत्यादि कम। अस्य शास्त्र से एकम एका पंक्ति, तस्य शास्त्र से एका पंक्ति कुर्वन्ति ते पल्लव ग्रहिता। इदानीम् अवगतम्। मार्गे आसम आसम अतः वाक्यम महोदय प्रयास अत्यंतम मन उपकाराय भविष्यति ये ये सन्ति नूतन गवेषकाः अतः सन्निमित्तं भवन्तः न केवलं धन्यवादाः भवन्तः सर्वेषां कवे नूतन नूतन गवेषकाणां पक्षतः वन्दनीयाः सन्ति। अतः एतादृश प्रयास प्रतिगुरुवासर भवतु, प्रति गुरुवासरे सर्वे समूह अतः तो 42 इत पूर्व पंचाशत आसन इधान 41 सी 41 अहम तो किंचित विलंबेन आगतवान तर्गे अतः प्रयास तो अत्यंत स्वागत योग्य महोदय। अतः सर्वेषा गवेशका पक्षता अहम धन्यवाद विज्ञापया महोदय। भुवनेश्वर शास्त्री परिषद सदैव नूतन नूतन प्रयोग करोति एव अग्रे अपि करिष्यति। अस्तु प्रश्न नास्ति। कैन वी अरेंज एनी or go for any scientific research in the field of Sanskrit literature? Particularly in the field of literature or poetics, Sanskrit poetics. Any research, whenever there is a research, it is scientific. If it is not scientific, it is not research. If you write any paper or if you write any book, on the basis of the research findings, it should be scientific. Scientific doesn't mean only laboratory and science. Scientific means you, if you have read logic, inductive and deductive logic. Scientific method, scientific method. A person who is reading and writing in the secretariat and claims to be a knowledgeable man, he writes without any training. He has no training,
no expertise. If a person has expertise and his analysis is convincingly done with coherence with research methodology. What is a research methodology? It is a scientific approach to the subject. Certain scientific approach. Scientific approach means a systematic approach to the subject. A systematic approach is scientific approach. Scientific approach is not the science alone, physical science. We are also scientists. I had been to St. Petersburg. I was working in the Academy of Science as a scientist. But what do you mean by scientist? We are language and literature scientists. We are humans, humanity scientists. So, we make a scientific study. Upakrama, upasanghara, apatakima, susanta, karika, karika, karika vadatu. Susanta, susanta raj. Nasriyate. अरे उपक्रम उपसंहार कह जा अपूर्वता फलम मार्कंड बाबू अपूर्वता फलम प्राप्ति ही पूर्व फलम अस्माकं देशे अपि अहम अनंतरम अन्यस्मिन् कालांसे तद् वदिष्यामि अद्यं पुर्यामस्मि पुरी नगरे अस्मि तदा मम मत समीपे तत किमपि कापि सामग्री न वर्तते अस्तुतावत् एनीथिंग व्हिच इज डन in a systematic way is a scientific study. Scientific study means you rise to a up and then down, then conclude. Like a drama. It's a drama. A play started from what? From prelude, then interlude. Then epilogue. From prelude, you rise up to climax, then come down and down, and then conclude. Vijaya Bindu Pataka Prakari Parallel. Thank you. Athava, the other is Mukhasanti, Pratimukhasanti, Garbha, Vimasa, Upasamuriti. It's a rising, the play is rising above, then comes down. आरंभ जत्न प्रत्याशा नियताप्ति फलागम सो दिस इज अ सिस्टम ऑफ बिल्डिंग ऑफ ए थ्योरी आरंभ जत्न देन नियताप्ति देन फलागम यू गेट द रिजल्ट सो दिस इज अ साइंटिफिक मेथड दिस साइंटिफिक मेथड इज एक्सेप्टेड इन अ थेसिस You introduce the subject. Say the necessity, the relevance of the subject. Then about the subject. Then analysis of the subject. Then conclude the subject. So this is a method in which you do project report. You do some PhD theses. You do some postdoctoral theses. You do some more researches. How you do? You introduce, analyze literary study. Review of literature. You make a review of literature. What work has been done so far? So that my work will stand on this. So this is the basic, the background, the foundation. On the foundation, my work will start. So you have to show the foundation in the analysis of literature. So that is a review of literature. Then you introduce the subject. You introduce the relevance of the subject. Why you are going to do that? Because it has already been said. If it is already there, then why you are doing this? So you then introduce it, the relevance, and then enter to the deep into the subject, expand it, analyze it, conclude it.
So this is a scientific method. So not only that, in social sciences, economics, psychology, political science, geography, all the anthropology, all of them also do the scientific research in this way. When the method is scientific, it is research methodology. It doesn't require whether you have adopted MLS style sheet or not. You adopt your methodology. You adopt German methodology. You make paragraphs. You may not do paragraph 0013 three-step paragraphs. You make one-step paragraph. I have made it in my thesis. One chapter having 40 paragraphs or 30 paragraphs. 30 paragraphs. Paragraph number 5 has A, B, C, D. Over. So you can adopt your methodology, but it should be scientific. Okay? Sujit, is it clear? Yes, sir. Sir, clear. अस्तु बहु शोभनम् इतोपि प्रश्नम् अस्ति वा नचेत् किं समापयामः वा अद्य अद्यतन कार्यक्रम समापय वा अद्यतन चर्चा अस्तु तावत् अद्यतनं भवतु नाम सम्यक् तु जातमेव प्रश्नोत्तरमपि इतोपि अधिकं ज्ञानवर्धकम् आसीत् एव सम्प्रति आनुष्ठानिकतया धन्यवाद ज्ञापनं करिष्यन्ति